प्रिय भक्तगण, अब आप लोगों के सामने शेष सुंदरकांड संपूर्ण रामायण वाल्मीकि का अगला भाग प्रस्तुत करने जा रही हूँ। वह है 11 से 14 सर्ग है और क्रमशः इसी तरह थोड़े थोड़े अंशों में मैं आपके सामने प्रस्तुत करूँगी, जिसे आप दैनिक जीवन में अपनाएंगे। बहुत ही अच्छा शुभ फलदायक होगा। एकादशः सर्गः। अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगाम चापरां चिन्तां सीतां प्रति महाकपिः। न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी, न भोक्तुं वाप्यलङ्कर्तुं न पानमुपसेवितुं, नान्यं नरमुपस्थातुं सुराणामपि चेश्वरम्। न हि रामसमः कश्चिद्विद्यते त्रिदशेष्वपि, अन्येयमिति निश्चित्य पानभूमौ चचारसः। क्रीडितेनापराः क्लान्ता गीतेन च तथा पराः, नृत्तेन चापराः क्लान्ताः पानविप्रहतास्तथा। मुरजेषु मृदङ्गेषु पीठिकासु च संस्थिताः, तथा स्तरणमुख्येषु संविष्टाश्चापराः स्त्रियः। अङ्गनानां सहस्रेण भूषितेन विभूषणैः, रूपसल्लापशीलेन युक्तगीतार्थभाषिणा, देशकालाभियुक्तेन युक्तवाक्याभिधायिना। रताभिरतसंसुप्तं ददर्श हरियूथपः, तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः। गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः, स राक्षसेन्द्रः शुशुभे ताभिः परिवृतः स्वयं। करेणुभिर्यथारण्ये परिकीर्णो महाद्विपः, सर्वकामैरुपेताञ्च पानभूमिं महात्मनः। ददर्श हरिशार्दूलस्तस्य रक्षः पतेर्गृहे, मृगाणां महिषाणां च वराहाणां च भागशः। तत्र न्यस्तानि मांसानि पानभूमौ ददर्श सः, रौक्मेषु च विशालेषु भाजनेष्वर्धभक्षितान्। ददर्श हरिशार्दूलो मयूरान् कुक्कुटांस्तथा, वराहवार्ध्राणसकान् दधिसौवर्चलायुतान्। शल्यान् मृगमयूरांश्च हनुमानन्ववैक्षत, कृकरान् विविधान् सिद्धांश्च कोरानर्धभक्षितान्। महिषानेकशल्यांश्च छागांश्च कृतनिष्ठितान्, लेह्यानुच्चावचान् पेयान् भोज्यानि विविधानि च। तथाम्ललवणोत्तंसैर्विविधैरागषाढवैः, हारनूपुरकेयूरैरपविद्धैर्महाधनैः। पानभाजनविक्षिप्तैः फलैश्च विविधैरपि, कृतपुष्पोपहाराभूरधिकं पुष्यति श्रियम्। तत्र तत्र च विन्यस्तैः सुश्लिष्टैः शयनासनैः, पानभूमिर्विनावह्निं प्रदीप्तेवोपलक्ष्यते। बहुप्रकारैर्विविधैर्वरसंस्कारसंस्कृतैः, मांसैः कुशलसम्पृक्तैः पानभूमिगतैः पृथक्। दिव्याः प्रसन्ना विविधाः सुराः कृतसुरा अपि, शर्करासवमाध्वीकपुष्पासवफलासवाः। वासचूर्णैश्च विविधैर्मृष्टास्तैस्तैः पृथक् पृथक्। सन्तता शुशुभे भूमिर्माल्यैश्च बहुसंस्थितैः, हिरण्मयैश्च विविधैर्भाजनैः स्फाटिकैरपि, जाम्बूनदमयैश्चान्यैः करकैरभिसंवृता। राजतेषु च कुम्भेषु जाम्बूनदमयेषु च, पानश्रेष्ठं तदा भूरि कपिस्तत्र ददर्शः। सोपश्यच्छातकुम्भानि सीधोर्मणिमयानि च, राजतानि च पूर्णानि भाजनानि महाकपिः।
क्वचिदल्पावशेषाणि क्वचित् पीतानि सर्वशः क्वचिन्नैव प्रपीतानि पानानि सददर्शः क्वचित् भक्ष्यांश्च विविधान् क्वचित् पानानि भागशः क्वचिदन्नावशेषाणि पश्यन् वै विचचारः क्वचित् प्रभिन्नैः करकैः क्वचिदालोलितैर्घटैः क्वचित् सम्पृक्तमाल्यानि जलानि च फलानि च शयनान्यत्र नारीणां शुभ्राणि बहुधा पुनः परस्परं समाश्लिष्य काश्चित् सुप्ता वराङ्गनाः काश्चिच्च वस्त्रमन्यस्याः स्वपन्त्याः परिधाय च आहृत्य चाबलाः सुप्ता निद्राबलपराजिताः तासामुच्छ्वासवातेन वस्त्रं माल्यं च गात्रजम् नात्यर्थं स्पन्दते चित्रं प्राप्य मन्दमिवानिलम् चन्दनस्य च शीतस्य शीधोर्मधुरसस्य च विविधस्य च माल्यस्य धूपस्य विविधस्य च बहुधा मारुतस्तत्र गन्धं विविधमुद्वहन् स्नानानां चन्दनानां च धूपानां चैव मूर्छितः प्रववौ सुरभिर्गन्धो विमाने पुष्पके तदा श्यामावदातास्तत्रान्याः काश्चित् कृष्णावराङ्गनाः काश्चित् काञ्चनवर्णाङ्ग्यः प्रमदा राक्षसालये तासान्निद्रावशत्वाच्च मदनेन विमूर्छितम् पद्मिनीनां प्रसुप्तानां रूपमासीद्यथैव हि एवं सर्वमशेषेण रावणान्तः पुरं कपिः ददर्श सुमहातेजाः न ददर्श च जानकीम् निरीक्षमाणश्च तदा तास्त्रियः स महाकपिः जगाम महतीं चिन्तां धर्मसाध्वसशङ्कितः परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थं धर्मलोपं करिष्यति न हि मे परदाराणां दृष्टिर्विषयवर्तिनी अयं चात्र मया दृष्टः परदारापरिग्रहः तस्य प्रादुरभूच्चिन्ता पुनरन्या मनस्विनः निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कामं दृष्टा मया सर्वा विश्वस्ता रावणस्त्रियः न हि मे मनसः किञ्चिद्वैकृत्यमुपजायते मनो हि हेतुः सर्वेषामिन्द्रियाणां प्रवर्तने शुभाशुभास्वस्थासु तच्च मे सुव्यवस्थितम् नान्यत्र हि मया शक्या वैदेही परिमार्गितुम् स्त्रियो हि स्त्रीषु दृश्यन्ते सदा सम्परिमार्गणे यस्य सत्त्वस्य या योनिस्तस्यां तत्परिमार्ग्यते न शक्या प्रमदा नष्टा मृगीषु परिमार्गितुम् तदिदं मार्गितं तावच्छुद्धेन मनसा मया रावणान्तः पुरं सर्वं दृश्यते न तु जानकी देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् नैवापश्यत जानकीम् तामपश्यन् कपिस्तत्र पश्यंश्चान्या परस्त्रियः अपक्रम्य तदा वीरः प्रध्यातुमुपचक्रमे स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः आपानभूमिमुत्सृज्य तद्विचेतुं प्रचक्रमे इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 11 सर्गः 12 सर्गः सतस्य मध्ये भवनस्य मारुतिः लतागृहांश्चित्रगृहान् निशागृहान् जगाम सीतां प्रतिदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनाम्
सचिन्तयामास ततो महाकपिः प्रियामपश्यन् रघुनन्दनस्य ताम् ध्रुवं हि सीतां म्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली सा राक्षसानां प्रवरेण जानकी स्वशीलसंरक्षणतत्परा सती अनेन नूनं प्रतिदुष्टकर्मणा हता भवेदार्यपथे परे स्थिता विरूपरूपा विकृता विवर्चसो महाननादीर्घविरूपदर्शनाः समीक्ष्य सा राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा सीतामदृष्ट्वा ह्यनवाप्य पौरुषं विहृत्य कालं सह वानरैश्चिरम् न मेऽस्ति सुग्रीवसमीपगा गतिः सुतीक्ष्णदण्डो बलवांश्च वानरः दृष्टमन्तः पुरं सर्वं दृष्टा रावणयोषितः न सीता दृश्यते साध्वी वृथा जातो मम श्रमः किं नु मां वानराः सर्वे गतं वक्ष्यन्ति सङ्गताः गत्वा तत्र त्वया वीर किं कृतं तद्वदस्व नः अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां ध्रुवं प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने किं वा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सः गतं पारं समुद्रस्य वानराश्च समागताः अनिर्वेदः श्रियो मूलमनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः करोति सफलं जन्तोः कर्म यत्तत् करोति सः तस्मादनिर्वेदकृतं यत्नं चेष्टेऽहमुत्तमम् भूयस्तावद्विचेष्यामि देशान् रावणपालितान् आपानशाला विचितास्तथा पुष्पगृहाणि च चित्रशालाश्च विचिता भूयः क्रीडागृहाणि च निष्कुटान्तररथ्याश्च विमानानि च सर्वशः इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे भूमिगृहांश्चैत्यगृहान् गृहातिगृहकानपि उत्पतन्निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः अपावृण्वंश्च द्वाराणि कवाटान्यवघाटयन् प्रविशन्निष्पतंश्चापि प्रपतन्नुत्पतन्नपि सर्वमप्यवकाशं स विचचार महाकपिः चतुरङ्गुळमात्रोऽपि नावकाशः स विद्यते रावणान्तःपुरे तस्मिन् यं कपिर्न जगाम सः प्राकारान्तररथ्याश्च वेदिकाश्चैत्यसंश्रयाः दीर्घिकाः पुष्करिण्यश्च सर्वं तेनावलोकितम् राक्षस्यो विविधाकारा विरूपा विकृतास्तथा दृष्टा हनुमता तत्र न तु सा जनकात्मजा रूपेणा प्रतिमालोके वरा विद्याधरस्त्रियः दृष्टा हनुमता तत्र न तु राघवनन्दिनी नागकन्यावरारोहाः पूर्णचन्द्रनिभाननाः दृष्टा हनुमता तत्र न तु सीता सुमध्यमा प्रमथ्य राक्षसेन्द्रेण नागकन्याबलाद्धृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी सोपश्यन्स्तां महाबाहुः पश्यन्श्चान्यावरस्त्रियः विषसादमुहुर्धीमान् हनुमान् मारुतात्मजः उद्योगं वानरेन्द्राणां प्लवनं सागरस्य च व्यर्थं वीक्ष्यानिलसुतश्चिन्तां पुनरुपागमत्
अवतीर्य विमानाच्च हनुमान् मारुतात्मजः चिन्तामुपजगामाथ शोकोपहतचेतनः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 12 सर्गः। 13 सर्गः। विमानात्तु सुसंक्रम्य प्राकारं हरियूथपः हनुमान् वेगवानासीद् यथा विद्युद्घनान्तरे। सम्परिक्रम्य हनुमान् रावणस्य निवेशनात् अदृष्ट्वा जानकीं सीतामब्रवीद्वचनं कपिः। भूयिष्ठन् लोडिता लङ्का रामस्य चरता प्रियं न हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनाम्। पल्वलानि तटाकानि सरांसि सरितस्तथा नद्योऽनुपवनान्ताश्च दुर्गाश्च धरणीधराः। लोडिता वसुधा सर्वा न तु पश्यामि जानकीम्। इह सम्पातिना सीता रावणस्य निवेशने। आख्याता गृध्रराजेन न च पश्यामि तामहम्। किं नु सीताथ वैदेही मैथिली जनकात्मजा। उपतिष्ठेत विवशा रावणं दुष्टचारिणम्। क्षिप्रमुत्पततो मन्ये सीतामादाय रक्षसः। बिभ्यतो रामबाणानामन्तरा पतिता भवेत्। अथवा ह्रियमाणायाः पथि सिद्धनिषेविते। मन्ये पतितमार्याया हृदयं प्रेक्ष्य सागरम्। रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये विशालाक्ष्या त्यक्तं जीवितमार्यया। उपर्युपरि वा नूनं सागरं क्रमतस्तदा विवेष्टमाना पतिता सागरे जनकात्मजा। अहो क्षुद्रेण वानेन रक्षन्ति शीलमात्मनः। अबन्धुर्भक्षिता सीता रावणेन तपस्विनी। अथवा राक्षसेन्द्रस्य पत्नीभिरसिते क्षणा। अदुष्टा दुष्टभावाभिर्भक्षिता सा भविष्यति। सम्पूर्णचन्द्रप्रतिमं पद्मपत्रनिभेक्षणं रामस्य ध्यायति वक्त्रं पञ्चत्वं कृपणागता। हा रामलक्ष्मणेत्येवं हायोध्ये चेति मैथिली। विलप्य बहुवैदेही न्यस्तदेहा भविष्यति। अथवा निहिता मन्ये रावणस्य निवेशने। नूनं लालप्यते सीता पञ्जरस्थे वशारिका। जनकस्य सुता सीता रामपत्नी सुमध्यमा। कथमुत्पलपत्राक्षी रावणस्य वशं व्रजेत्। विनष्टा वा प्रणष्टा वा मृता वा जनकात्मजा। रामस्य प्रियभार्यस्य न निवेदयितुं क्षमम्। निवेद्यमाने दोषस्यादनिवेदने। कथं नु खलु कर्तव्यं विषमं प्रतिभाति मे। अस्मिन्नेवं गते कार्ये प्राप्तकालं क्षमं च किम्। भवेदिति मतं भूयो हनुमान् प्रविचारयत्। यदि सीतामदृष्ट्वाहं वानरेन्द्रपुरीमितः गमिष्यामि ततः को मे पुरुषार्थो भविष्यति। ममेदल्लङ्घनं व्यर्थं सागरस्य भविष्यति। प्रवेशश्चैव लङ्कायाः राक्षसानां च दर्शनम्। किं मां वक्ष्यति सुग्रीवो हरयो वा समागताः। किष्किन्धां समनुप्राप्तं तौ वा दशरथात्मजौ। गत्वा तु यदि काकुत्स्थं वक्ष्यामि परमप्रियम्।
न दृष्टेति मया सीता ततस्त्यक्ष्यति जीवितम् परुषं दारुणं क्रूरं तीक्ष्णमिन्द्रियतापनम् सीतानिमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति तन्तु कृच्छ्रगतं दृष्ट्वा पञ्चत्वगतमानसम् भृशानुरक्तो मेधावी न भविष्यति लक्ष्मणः विनष्टौ भ्रातरौ श्रुत्वा भरतोऽपि मरिष्यति भरतं च मृतं दृष्ट्वा शत्रुघ्नो न भविष्यति पुत्रान् मृतान् समीक्ष्याथ न भविष्यन्ति मातरः कौसल्या च सुमित्रा च कैकेयी च न संशयः कृतज्ञः सत्यसन्धश्च सुग्रीवः प्लवगाधिपः रामं तथा गतं दृष्ट्वा ततस्त्यक्ष्यति जीवितम् दुर्मना व्यथिता दीना निरानन्दा तपस्विनी पीडिता भर्तृशोकेन रुमात्यक्ष्यति जीवितम् वालिजेन तु दुःखेन पीडिता शोककर्षिता पञ्चत्वं च गते राज्ञि तारापि न भविष्यति माता पित्रोर्विनाशेन सुग्रीवव्यसनेन च कुमारोऽप्यङ्गदः कस्माद् धारयिष्यति जीवितम् भर्तृजेन तु दुःखेन ह्यभिभूता वनौकसः शिरांस्यभिहनिष्यन्ति तलैर्मुष्टिभिरेव च सान्त्वेनानुप्रदानेन मानेन च यशस्विना लालिताः कपिराजेन प्राणास्त्यक्ष्यन्ति वानराः न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडामनुभविष्यन्ति समेत्य कपिकुञ्जराः सपुत्रदाराः सामात्या भर्तृव्यसनपीडिताः शैलाग्रेभ्यः पतिष्यन्ति समेषु विषमेषु च विषमुद्बन्धनं वापि प्रवेशं ज्वलनस्य वा उपवासमथो शस्त्रं प्रचरिष्यन्ति वानराः घोरमारोदनं मन्ये गते मयि भविष्यति इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसाम् सोऽहन्नैव गमिष्यामि किष्किन्धान्नगरीमितः न च शक्ष्याम्यहं द्रष्टुं सुग्रीवं मैथिलीं विना मय्यगच्छति चेहस्थे धर्मात्मानौ महारथौ आशयातौ धरिष्येते वानराश्च मनस्विनः हस्तादानो मुखादानो नियतो वृक्षमूलिकः वानप्रस्थो भविष्यामि यदृष्ट्वा जनकात्मजाम् सागरानूपजे देशे बहुमूलफलोदके चितां कृत्वा प्रवेक्ष्यामि समिद्धमरणीसुतम् उपविष्टस्य वा सम्यग्लिङ्गिनीं साधयिष्यतः शरीरं भक्षयिष्यन्ति वायसाश्वापदानि च इदं महर्षिभिर्दृष्टं निर्याणमिति मे मतिः सम्यगापः प्रवेक्ष्यामि न चेत् पश्यामि जानकीं सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्ना चिररात्रियं मम सीतामपश्यतः तापसो वा भविष्यामि नियतो वृक्षमूलिकः नीतः प्रतिगमिष्यामि ताम दृष्ट्वासि ते क्षणाम् यदि तः प्रतिगच्छामि सीतामनधिगम्यताम् अङ्गदः सह तैः सर्वैर्वानरैर्न भविष्यति विनाशे बहवो दोषा जीवन् भद्राणि पश्यति तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवितसङ्गमः एवं बहुविधं दुःखं मनसा धारयन् मुहुः नाध्यगच्छत्तदा पारं शोकस्य कपिकुञ्जरः रावणं वा वधिष्यामि दशग्रीवं महाबलम्
काममस्तु हृता सीता प्रत्याचीर्णं भविष्यति। अथ वैनं समुत्क्षिप्य उपर्युपरि सागरम् रामायोपहरिष्यामि पशुं पशुपतेरिव इति चिन्तां समापन्नः सीतामनधिगम्यताम् ध्यानशोकपरीतात्मा चिन्तयामास वानरः। यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः। सम्पाति वचनाच्चापि रामं यद्यानयाम्यहम् अपश्यन् राघवो भार्यान् निर्दहेत् सर्ववानरान् इहैव नियताहारो वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः। अशोकवनिका चेयन् दृश्यते या महाद्रुमा इमामधिगमिष्यामि न हीयं विचिता मया। वसून् रुद्रांस्तथादित्यान् अश्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसान् शोकवर्धनः। जित्वा तु राक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय यथा सिद्धिं तपस्विने। सः मुहूर्तमिव ध्यात्वा चिन्तावग्रथितेन्द्रियः उदतिष्ठन्महातेजा हनुमान् मारुतात्मजः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। सतेभ्यस्तु नमस्कृत्य सुग्रीवाय च मारुतिः दिशः सर्वाः समालोक्य यशोकवनिकां प्रति स गत्वा मनसा पूर्वमशोकवनिकान् शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः। ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका पुण्या सर्वसंस्कारसंस्कृता। रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् भगवानपि सर्वात्मा नातिक्षोभं प्रवाति वै। संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं मे संविधास्यन्ति देवाः सर्षिगणास्त्विह। ब्रह्मा स्वयंभूर्भगवान् देवाश्चैव दिशन्तु मे सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभृत् वरुणः पाशहस्तश्च सोमादित्यौ तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्ये ह्यदृष्टाः पथि गोचराः। तदुन्नसं पाण्डुरदन्तमव्रणं शुचिस्मितं पद्मपलाशलोचनं द्रक्ष्ये तदार्यावदनं कदान्वहं प्रसन्नताराधिपतुल्यदर्शनं। क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणालङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कथन्नु मे दृष्टिपथेद्य सा भवेत्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे त्रयोदशः सर्गः। चतुर्दशः सर्गः। समुहूर्तमिव ध्यात्वा मनसा चाधिगम्यताम् अवप्लुतो महातेजाः प्राकारन्तस्य वेश्मनः स तु संहृष्टसर्वाङ्गः प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तादौ ददर्श विविधान् द्रुमान् सालानशोकान् भव्यांश्च चम्पकांश्च सुपुष्पितान्
उद्दालकान्नागवृक्षांश्चूतान् कपिमुखानपि अथाम्रवणसञ्छन्नान् लताशतसमावृतान् ज्यामुक्त इव नाराचः पुप्लुवे वृक्षवाटिकाम् सप्रविश्य विचित्रान्तां विहगैरभिनादिताम् राजतैः काञ्चनैश्चैव पादपैः सर्वतो वृताम् विहगैर्मृगसङ्घैश्च विचित्रान् चित्रकाननाम् उदितादित्यसङ्काशान् ददर्श हनुमान् कपिः वृतान् नानाविधैर्वृक्षैः पुष्पोपगफलोपगैः कोकिलैर्भृङ्गराजैश्च मत्तैर्नित्यनिषेविताम् प्रहृष्टमनुजे काले मृगपक्षिसमाकुले मत्तबर्हिणसङ्घुष्टान् नानाद्विजगणायुताम् मार्गमाणो वरारोहान् राजपुत्रीमनिन्दिताम् सुखप्रसुप्तान् विहगान् बोधयामास वानरः उत्पतद्भिर्द्विजगणैः पक्षैः सालाः समाहताः अनेकवर्णा विविधा मुमुचुः पुष्पवृष्टयः पुष्पावकीर्णः शुशुभे हनुमान् मारुतात्मजः अशोकवनिका मध्ये यथा पुष्पमयो गिरिः दिशः सर्वाः प्रधावन्तं वृक्षषण्डगतं कपिः दृष्ट्वा सर्वाणि भूतानि वसन्त इति मेनिरे वृक्षेभ्यः पतितैः पुष्पैरवकीर्णा पृथग्विधैः रराजवसुधा तत्र प्रमदेव विभूषिता तरस्विना ते तरवस्तरसाभिप्रकम्पिताः कुसुमानि विचित्राणि ससृजुः कपिना तदा निर्धूतपत्रशिखराः शीर्णपुष्पफलाद्रुमाः निक्षिप्तवस्त्राभरणा धूर्ता इव पराजिताः हनूमता वेगवता कम्पितास्ते नगोत्तमाः पुष्पपर्णफलान्याशु मुमुचुः पुष्पशालिनः विहङ्गसङ्घैर्हीनास्ते स्कन्धमात्राश्रयाद्रुमाः बभूवुरगमाः सर्वे मारुतेनेव निर्धुताः निर्धूतकेशी युवतिर्यथा मृदितवर्णका निष्पीतशुभदन्तोष्ठी नखैर्दन्तैश्च विक्षता तथा लाङ्गूलहस्तैश्च चरणाभ्यां च मर्दिता बभूवाशोकवनिका प्रभग्नवरपादपा महालतानां दामानि व्यथमत्तरसा कपिः यथा प्रावृषिविन्ध्यस्य मेघजालानि मारुतः स तत्र मणिभूमीश्च राजतीश्च मनोरमाः तथा काञ्चनभूमीश्च ददर्श विचरन् कपिः वापीश्च विविधाकाराः पूर्णाः परमवारिणा महार्हैर्मणिसोपानैरुपपन्नास्ततस्ततः मुक्ता प्रवालसिकताः स्फाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिश्चित्रैस्तीरजैरुपशोभितैः फुल्लपद्मोत्पलवनाश्चक्रवाकोपकूजिताः नत्यूहरुतसङ्घुष्टा हंससारसनादिताः दीर्घाभिर्द्रुमयुक्ताभिः सरद्भिश्च समन्ततः अमृतोपमतोयाभिः शिवाभिरुपसंस्कृताः लताशतैरवतताः सन्तानकुसुमावृताः नानागुल्मावृतघनाः करवीरकृतान्तराः ततोऽम्बुधरसङ्काशं प्रवृद्धशिखरं गिरिं विचित्रकूटं कूटैश्च सर्वतः परिवारितं शिलागृहैरवततं नानावृक्षैः समावृतम्
ददर्श हरिशार्दूलो रम्यं जगति पर्वतं ददर्श च नगात्तस्मान्नदीं निपतितां कपिः अङ्कादिवसमुत्पत्य प्रियस्य पतितां प्रियां जले निपतिताग्रैश्च पादपैरुपशोभितां वार्यमाणामिव क्रुद्धां प्रमदां प्रियबन्धुभिः पुनरावृत्ततो याञ्च ददर्श स महाकपिः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां तस्या दूरात् स पद्मिन्यो नानाद्विजगणायुताः ददर्श हरिशार्दूलो हनुमान् मारुतात्मजः कृत्रिमान् दीर्घिकान् चापि पूर्णान् शीतेन वारिणा मणिप्रवरसूपानां मुक्तासिकतशोभितां विविधैर्मृगसङ्घैश्च विचित्रान् चित्रकाननां प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा काननैः कृत्रिमैश्चापि सर्वतः समलङ्कृताम् ये केचित्पादपास्तत्र पुष्पोपगफलोपगाः सच्छत्राः सवितर्दीकाः सर्वे सौवर्णवैदिकाः लताप्रतानैर्बहुभिः पर्णैश्च बहुभिर्वृतां काञ्चनीं शिंशुपामेकां ददर्श हरियूथपः वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः सोपश्यद्भूमिभागांश्च गर्तप्रस्रवणानि च सुवर्णवृक्षानपरान् ददर्श शिखिसन्निभान् तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः तां काञ्चनैस्तरुगणैर्मारुतेन च वीजितां किङ्किणीशतनिर्घोषान् दृष्ट्वा विस्मयमागमत् सपुष्पिताग्रान् रुचिरान् तरुणाङ्कुरपल्लवान् तामारुह्य महाबाहुः शिंशुपां पर्णसंवृताम् इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इतश्चेतश्च दुःखार्तान् सम्पतन्तीं यदृच्छया अशोकवनिकाचेयन् दृढन् रम्या दुरात्मनः चम्पकैश्चन्दनैश्चापि वकुलैश्च विभूषिता इयं च नलिनी रम्या द्विजसङ्घनिषेविता इमां सा राममहिषी नूनमेष्यति जानकी सा रामा राममहिषी राघवस्य प्रिया सती वनसञ्चारकुशला नूनमेष्यति जानकी अथवा मृगशावाक्षी वनस्यास्य विचक्षणा वनमेष्यति सार्येह रामचिन्तानुकर्षिता रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासे रता नित्यमेष्यते वनचारिणी वनेचराणां सततं नूनं स्पृहयते पुरा रामस्य दयिता भार्या जनकस्य सुता सती सन्ध्याकालमनाश्यामा ध्रुवमेष्यति जानकी नदीं चेमां शुभजलान् सन्ध्यार्थे वरवर्णिनी तस्याश्चाप्यनुरूपेयमशोकवनिका शुभा शुभा या पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता यदि जीवति सा देवी ताराधिपनिभानना आगमिष्यति सावश्यमिमां शिवजलान् नदीम् एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् अवेक्षमाणश्च ददर्श सर्वं सुपुष्पिते पर्णघने निलीनः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे
चतुर्दशः सर्गः। भक्त वत्सल जय हनुमान की जय हो।